अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः पाणिनिराध्यायन पतञ्जलिभ्यः सिद्धविद्यासम्प्रदायगुरुभ्यो नमः मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरण सिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतं तत् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टाषष्टितमः पाठः गतपाठः प्रवृत्तः। अत्र आदौ तावत् सूत्रं यदस्माभिः पठितं तत् व्रते इति। तत्र व्रतार्थे गम्यमाने धातोः णिनि प्रत्ययः भवति सुबन्ते उपपदे इति सूत्रस्य अर्थः दृष्टः। स्थण्डिले शायि इति उदाहरणं साधितम्। स्थण्डिले शेते इति व्रतम् इति तत्र णिनि प्रत्ययान्तः शब्दः स्थण्डिल इति सप्तम्यन्ते उपपदे शी धातोः शी अर्थात् शीङ् शयनार्थकः यः धातुः तस्मात् धातोः णिनि प्रत्यये कृते स्थण्डिले शायि इति रूपम् अस्माभिः साधितम्। ततः अग्रे सूत्रमस्माभिः पठितं बहुलमाभीक्ष्ण्ये इति। एतस्य तत्र अर्थः दृष्टः यत् पौनः पुण्ये द्योत्ये सुबन्ते उपपदे णिनिः स्यात्। णिनिः इति प्रत्ययः भवति। क्षीरपायिणः उशीनराः इति उदाहरणं तत्र साधितम्। ततः अस्माभिः मनः इति सूत्रमपि पठितमासीत् खलु अन्यः। आं महोदय कृतम्। एकक्षणम्। मनः इति सूत्रम् अपि पठितं सुपि मन्यते णिनिः स्यात् नाम सुबन्ते उपपदे मन् धातोः णिनि प्रत्ययः भवति इति अस्य अर्थः दृष्टः दर्शनीयमानी इति तत्र उदाहरणं च अस्माभिः साधितम्। ततः एतावन्ति सूत्राणि गते पाठे पठितानि। इदानीम् अस्माकं क्रमे तत्र नवषष्टितमः पाठः अथवा सप्ततितमः पाठः आरब्धः भवति। गते पाठे ये विषयाः पठिताः ते भवतां स्पष्टाः स्युः इति अहं चिन्तयामि। इदानीं तावत् अग्रिमं सूत्रं पठामः। सूत्रं भवति आत्ममाने खश्च इति। तत्र आत्ममाने इति सप्तमी विभक्तेः एकवचनं भवति। खः इति प्रथमान्तं भवति च इति अव्ययपदं भवति। तत्र आत्मनः मानः आत्ममानः इति भवति। मानः नाम चिन्तनं मननम्। आत्मनः मानः आत्ममानः तस्मिन् आत्ममाने इति। धातोः प्रत्ययः परश्चेते अधिकाराः अत्र सम्बद्धाः भवन्ति। सुप्यजातो णिनिस्ताच्छीलिततः सुपि णिनिः इति अनुवर्तते। मनः इति च सूत्रम् अनुवर्तते। सूत्रस्य अर्थः यः ग्रन्थे उक्तः तम् एकवारं पश्यामः। स्वकर्म के मनने स्वकर्म के मनने वर्तमानात् मन्यतेः सुपि खश स्यात्। मन्यतेः सुपि खश स्यात् अर्थात्
स्व नाम स्वकीयं यद् वर्तते। हम्म? नाम मन धातुः यः वर्तते, अनुवृत्त्या यः मन धातुः लभ्यते, तस्य मन धातोः यः कर्ता सः कर्ता तस्य कर्म अपि भवेत् स्वकर्मके मनने इति। हम्म। सुपि सुबन्ते उपपदे खश् स्यात्। अर्थात् अत्र धातोः यः कर्ता अस्ति सः एव कर्म अपि भवति। तादृशं सुबन्तभूतं यदा उपपदं भवति तदा धातोः खश् प्रत्ययः भवति, चात्रिणिनिः चकारात्रिणिनिः प्रत्ययोऽपि भवति। उदाहरणे अधिका स्पष्टता भविष्यति। तर्हि खश् प्रत्ययपक्षे अत्र एकम् उदाहरणं द्रष्टव्यं वर्तते, ऋणिनि प्रत्ययपक्षे अपरम् उदाहरणं द्रष्टव्यं वर्तते। द्वयोः विग्रहः तु समानः भविष्यति। पण्डितम् आत्मानं मन्यते, ह? आत्मानं पण्डितं मन्यते। मन्यते नाम चिन्तयति, अहं पण्डितः अस्मि इति। तर्हि मन् धातोः कर्ता कः? यः चिन्तयन् अस्ति, यः आत्मानं पण्डितं चिन्तयन् अस्ति, नाम पण्डितः सः एव कः कर्ता, सः एव च अत्र कर्मत्वेनापि प्रयुज्यते पण्डितम्। एवं रीत्या मनधातोः कर्ता यः चिन्तकः अस्ति, यः चिन्तयन् अस्ति, यः एवं मन्यमानः अस्ति, सः एव अत्र कर्मरूपेण अपि अस्ति। अतः उक्तं स्वकर्मके मनने इति। हम्म। नाम यदा धातोः मनधातोः यः मनधातुना बुध्यते या क्रिया, तस्याः क्रियायाः अस्ति यः स्वः अर्थात् कर्ता, हम्म, तस्य कर्तुः सः एव कर्ता स्वयं यदा कर्म अपि अस्ति, हा, तदा मनधातोः खश् प्रत्ययः भवति स्वकर्मके मनने। हम्म। मननार्थे वर्तमानात् नाम मननार्थे विद्यते यः धातुः तस्मात् एवं खश् अपि च णिनिः भवति। तर्हि पश्यन्तु, पण्डितम् आत्मानं मन्यते, पण्डितं मन्यः। तर्हि अत्र पण्डित इति उपपदे तत्र पण्डित अम् नाम पण्डितम् इति कर्मण्युपपदे मन धातोः खश् प्रत्ययः भवति। खशः तत्र अवशिष्यते। तर्हि प्रकृते पण्डित अम् मन् खश्, खशः खकारस्य इति संज्ञा भवति, शकारस्य इति संज्ञा भवति, अ इति अवशिष्यते। ततः प्रकृते खश् अस्ति षित्, षित्वात् सार्वधातुकमपि अस्ति। अतः सार्वधातुक प्रत्यये परतः अपि च कर्तृर्थे सार्वधातुकम् अस्ति। अतः मन धातुः यस्मिन् गणे अस्ति दशसु गणेषु, तद्गणसम्बद्धः यः विकरणप्रत्ययः श्यन् इति, सः अपि अत्र भवति। तर्हि का स्थितिः जायते? पण्डित अम् मन् श्यन् खश्। श्यनः य अवशिष्यते, खशः अ अवशिष्यते इति अस्माभिः दृष्टमेव। पण्डित अम् मन् य अ, मन्य अ इत्यत्र आम्, अतो गुण इत्यनेन पररूपं भविष्यति मन्य। न मन्य शनः यः अकारः, खशः च यः अकारः, अनयोः स्थाने अकारः एव भवति। तर्हि पण्डित अम् मन्य, सुबोधातु प्रातिपदिके इत्यनेन अमः लुक्, पण्डित मन्य, पण्डित मन्य इति स्थिते मन्य इति खिदन्तं सम्पन्नं, खिदन्तं सम्पन्नम् इति कारणतः अरुर्दुषदजन्तस्य मुम् इत्यनेन सूत्रेण पण्डित इति शब्दस्य मुमागमः भवति, तस्य मु इति अवशिष्यते। तर्हि पण्डित मु मन्य, पण्डितं मन्य, विभक्तिकार्ये कृते पण्डितं मन्यः इति रूपं सिद्धं भवति।
पण्डितमानी इत्यत्र तु क्लेशः नास्ति। पण्डितम् इति कर्मण्युपपदे मन् धातोः णिनि प्रत्ययः भवति। अन्या सर्वापि प्रक्रिया पूर्वं यथा साधितानि खलु क्षीरपायी अथवा तत्र स्थण्डिले शायी इत्यादीनि उदाहरणानि यथा साधितानि तद्वत् पण्डितं मानि णिनौ तत्र अदौपधायाः इत्यनेन सूत्रेण मकारोत्तरवर्तिनः अकारस्य दीर्घः भवति। मुमागमः तु न भवति यतः णिनिः खित् नास्ति। शन् अपि न भवति यतः णिनिः शित् नास्ति। अतः एवं भेदेन समाने एव अर्थे रूपभेदेन समाने एव अर्थे एतदुदाहरणद्वयं सिद्धं भवति। पण्डितं मन्यः पण्डितमानी इति मान्यः। महोदय, तत्र पण्डितं मन्यः इति युक्ते तत्र कर्मपदमस्ति किल, तत्र कर्ता इति कथं बुध्यते? नाम तत्र मन्यते, कः मन्यते? पण्डितः मन्यते वा? पण्डितः आत्मानं कं मन्यते? पण्डितमेव मन्यते ओ एवं वा, अस्तु अस्तु। इति अस्ति विषयः। पण्डितमानी अपि पण्डितमन्यः द्वयोः अर्थौ समानार्थकौ किल? आम्, अर्थः समानः। अस्तु। तथास्तु अर्थः समानः, रूपे भेदः अस्ति प्रत्ययभेदेन। आ यद्यपि तत्र कष् प्रत्ययस्य विधानं पूर्वं जातं, परन्तु अ, विकल्पेन निनि णिनिः प्रत्यय भवेत् इति कारणात् निनि प्रत्ययानन्तरं स्थापितम् एतत् सूत्रं किल? सत्यं सत्यं अस्तु अस्तु। तथा अस्ति इत्यस्ति मन्ये। ततः अग्रे किं कथयति? खित्यनव्ययस्य कालीं मन्या इत्यस्ति। खित्यनव्ययस्य इति सूत्रं पूर्वं पठितमस्ति। उदाहरणं प्रति गच्छामः। उदाहरणं साध्यते कालीं मन्या इति। तर्हि कथं विग्रहः इति चेत् तदेव आत्मानं कालीं मन्यते। काचित् महिला स्त्री या आत्मानं कोपादिषु अथवा कथञ्चिदपि कालीं मन्यते, अहं काली अस्मि इति कालीं मन्यते। तर्हि काली अम् इति कर्मण्यभूतं मनोधातोः तदेव खश् श्यन् तत्सर्वं भवति। काली मन्या इति स्थिते अत्र खित्यनव्ययस्य इत्यनेन काली इत्यत्र विद्यमानस्य दीर्घस्य ईकारस्य ह्रस्वः भवति। काली मन्या। तदनन्तरम् अत्र अरुर्दुषदजन्तस्य मम इत्यनेन मम आगमः भवति। कालिं मन्या इति उदाहरणं सिद्धं भवति। स्पष्टं वा मान्यः? आम् महोदय। सम्यक्। इदानीं दलकृत्यं विचार्यते। दलकृत्यमस्ति अत्र अनव्ययस्य इति किम्? परन्तु एतत् दलकृत्यं कस्य अस्ति? एतत् दलकृत्यम् आत्ममाने खश्च इति सूत्रस्य नास्ति। एतत् दलकृत्यम् अस्ति खित्यनव्ययस्य इति सूत्रस्य। खित्यनव्ययस्य इत्यत्र अनव्ययस्य इति किमर्थमुक्तं? नाम खिति प्रत्यये परतः, खिदन्ते प्रत्यये परतः यः दीर्घः तस्य ह्रस्वः भवति इति तस्य सूत्रस्य अर्थः। कस्य? खित्यनव्ययस्य इत्येतस्य। खिति अनव्ययस्य। यथा काली इत्यत्र काली इति शब्दः अव्ययं नास्ति, अनव्ययम् अस्ति। अनव्ययम् अस्ति इति कारणतः तत्र काली इत्यत्र विद्यमानस्य दीर्घस्य ह्रस्वः कृतः, परन्तु यत् अव्ययमस्ति तस्य ह्रस्वः न भवति। अनव्ययस्य इत्युक्तत्वात् यथा दिवामन्य इत्यस्ति। आत्मानं दिवा मन्यते। दिवा एकम् अव्ययमस्ति दिवसार्थे। तर्हि
मन्या इति तु खिदन्तम् अस्ति। खित् प्रत्ययः अत्र अस्ति आत्ममाने खश्च इत्यनेन। यथा तत्र पण्डितं मन्यः इत्यादिषु साधितं तद्वदत्रापि। तर्हि प्रकृते दिवा मन्या इति सर्वं जायते, किन्तु खित्यनव्ययस्य इत्यनेन ह्रस्वः न भवति। कुतः? यतः दिवा इति अनव्ययं नास्ति, अव्ययम् अस्ति। अव्ययम् अस्ति इति कारणतः दिवा इत्यत्र वकारोत्तरवर्ती अकारः तथैव तिष्ठति यथा अस्ति। यदि खित्यनव्ययस्य इत्यत्र अनव्ययस्य इति नोच्येत तर्हि अव्ययस्यापि ह्रस्वः स्यात्। दिवमन्या दिवं मन्या इति किमपि अनिष्टं रूपं स्यात् तन्मा भूते, तदर्थं तत्र अनव्ययस्य इत्युक्तम् इति वः। एतत् एतद्दलकृत्यं खित्यनव्ययस्य इति पूर्वं पठितस्य सूत्रस्य अस्ति, न तु आत्ममानेखश्च इत्येतस्य इति अत्र अवगन्तव्यम् अन्यः। परन्तु अत्र किमर्थं दत्तं महोदय? अत्र प्रसङ्गानुरोधेन, नाम यत्र समुचितः कालः आगमिष्यति तत्रैव प्रस्तौष्ये। अतः कारणात् अत्रैव प्रत्युदाहरणं दत्तवान्, पूर्वं न दत्तवान्। पूर्वं यदि दातव्यं स्यात् तर्हि किमपि तत्र नाम हित् प्रत्ययः आदौ परिचायनीयः अभविष्यत्। कोऽपि यद्यपि दातुं शक्नोति स्म, परन्तु ग्रन्थकारः अत्र स्वतन्त्रः। सः अत्रैव उचितं स्थानं पश्यन् अस्ति, अतः सः अत्र एव अस्य सूत्रस्य प्रत्युदाहरणविचारं कृतवान्, पूर्वं न कृतवान् इति। परन्तु अत्र दिवामन्या इति उक्तं किल महोदय? तत्र तु कर्म कर्तृ इति अ, समानकर्तकं समानकर्मपदं नास्ति किल? हाँ हाँ, यथा आत्मानं दिवा मन्यते, आत्मानं दिवा मन्यते। पण्डितमानि कथमस्ति? पण्डितम् आत्मानं मन्यते। आम्, दिवा आत्मानं मन्यते, पण्डितम् आत्मानं मन्यते। हा, तर्हि तत्र पण्डितं दिवा मन्यते इति भवति वा? पण्डितशब्दस्य अत्र प्रसङ्गः नास्ति। पण्डितशब्दस्य क्षम्यताम्, आत्मानं दिवा मन्यते इति भवति वा? आमामां तदेव आत्मानं दिवा आ, मन्यते। परन्तु तत्र कर्मपदं समानरीत्या कथम् अस्ति इति न अवगम्यते। आम्, नाम यः कोऽपि अहं दिवसः अस्मि इति चिन्तयन् अस्ति, अहं दिवसः अस्मि इति चिन्तयति, नाम आत्मानं दिवसं मन्यते, आत्मानं दिवसं चिन्तयति। यथा अहम् अस्मि जयकृष्णः, अहम् आत्मानं दिवसं चिन्तयामि। तर्हि अहमपि तर्हि अहमपि नाम अहं नाम मन धातोः कर्ता कः? अहमेव। पुनः आत्मानम् अहं कं चिन्तयन् अस्मि? दिवा। मम दृष्टौ अहं दिवा अपि अस्मि, नाम दिवसः अपि अस्मि, अतः तया दृष्ट्या तथा उच्यते। मम कर्ता अपि अहमेव, अपि च आत्मानं यत् चिन्तयामि तदपि अहमेव। तच्च कर्म अस्ति। दिवा इति अव्ययम् अस्ति, अतः तस्य एवमेव रूपम् अत्र दृश्यते। अस्तु महोदय, अस्तु। अवगम्यते वा मान्यः? अस्तु, पश्यामि तत्र एकवारं तत्र। स्वकर्म के मनने, नाम स्वयमेव यदा कर्म अपि भवति मनधातोः कर्ता इति, यथा पण्डितं मन्यः इत्यादिषु चिन्तितं तद्वत्। अस्तु महोदय, पश्यामि आम्। एकवारम्। अग्रे सूत्रमस्ति इच एकाचों प्रत्ययवच्चा इति। एतत् अस्य पदच्छेदादिकं पश्यामि। तत्र इचः इति षष्ठीविभक्तेः एकवचनान्तं पदं भवति। अपि च एकाचः इच एकाच एकाचः इत्यपि षष्ठ्यन्तं भवति। अं प्रत्ययवत् इति अव्ययं भवति, च इति अपि अव्ययं भवति। हम्म, हम्म। एतत्तु सूत्रं किञ्चित् भिन्नमेव कार्यं करोति।
अपि च गतसूत्रमस्ति अस्माकं षष्ठमाध्याय तृतीयाध्याये खलु। षष्ठाध्याय एतत् तु तृतीयाध्याये षष्ठाध्याये सूत्रमस्ति। तृतीयाध्यायस्य वर्तते। एतत् सूत्रं तु भिन्न भिन्नाध्यायस्य भिन्नप्रसङ्गस्य वर्तते। तर्हि तत्र प्रकृते एतः एतत्सूत्रानन्तरम् एतत् पठितमस्ति खित्यनव्ययस्य। तथा खिति इति अनुवर्तते। अपि च उत्तरपदाधिकारे एतत् सूत्रं पठितमस्ति। अलुगुत्तरपदे ततः उत्तरपदे इत्यनुवर्तते। अतः सूत्रार्थः भवति इजन्तात् एकाचः अं स्यात् सः च स्वाद्यंवत् खिदन्ते परे इति। नाम इजन्तात् एकाचः, इजन्तात् एकाचः नाम इजन्तः यः वर्तते। हम्म? अपि च एकाच् च सः भवेत् शब्दः। कश्चन शब्दः एकाच् भवेत्, अपि च इजन्तः भवेत्। तस्मात् अपि च एकाचः सः एकाच् अपि भवेत्। एकः अच् यस्मिन् सः एकाच्, इच् अन्ते यस्य सः इजन्तः। तस्य अम् इति आगमः भवति मन्यः। तस्य अम् इति आगमः भवति सः च कदा भवति एतत् पश्चात् पश्यामः। सः च अम्वत् इति पश्चात् पश्यामः। परन्तु इजन्तात् एकाचः शब्दात् परे नाम तादृशः शब्दः यः इजन्तः अपि भवेत् एकाचः अपि भवेत् तस्मात् परे तस्मात् परे यदा खिदन्तं किमपि शब्दरूपं भवति, कश्चन शब्दः खिदन्तः भवति नाम खित् प्रत्ययान्तः भवति, तदा तस्य नाम खिदन्ते उत्तरपदे तस्य तस्य कस्य यः इजन्तः एकाच् च अस्ति तस्य अम् आगमः भवति इत्युक्तम्। अपि च सः अम् स च स्वाद्यंवत् सु औजस् अम् औक्षस् इत्यादिषु यः अम् पठितः खलु तद्वत् भवेत् सः। अत्र उक्तं पश्यन्तु प्रत्ययवत्। आगमः प्रत्ययः न भवति, एषः आगमः अस्ति। कः? अम् आगमः। अतः सः अम् प्रत्ययवत् भवति इत्युक्तम्। नाम सुऔजस् इत्यादिषु यः अम् प्रत्यय पठितः तद्वत् सः भवति। कः? एतेन सूत्रेण विधीयते यः आगमः अम् सः। सम्यक्। आम् तत् सुबन्तमिव भवति इति वयं वदन्ति किल इजन्तादेकाच् आम्। अं स्यात् स च स्वादि अम्वत् खिदन्ते परे इति उक्तम् अस्ति। किमर्थं तस्य प्रयोजनं तु अग्रे ज्ञास्यते यदा रूपसिद्धिं करिष्यामः। अस्तु एवं खलु यत् सः अमागमः स्वादिषु यः अम् तद्वत् कृतः नाम प्रत्ययधर्मः तस्मिन् आनीतः। तत् किमर्थं तत्तु वयम् अचिरेण ज्ञास्यामः। उदाहरणं भविष्यति। उदाहरणं साधनीयं। गां मन्यः इति। तर्हि तत्र आत्मानं गां मन्यते इति विग्रहः करणीयः। गाम् इत्यत्र मूलशब्दः गो। गो अम् मन् इति स्थिते मन् धातुः आत्म तत्र किम् आत्ममाने खश्च इत्यनेन खश् प्रत्ययः विधीयते तस्य अ इति अवशिष्यते। मन्यः इति यथा पूर्वं साधितं तद्वदेव नाम श्यन् पररूपम् इत्यादिकं कृत्वा अमः च सुब्लुक् भवति गोमन्यः इति स्थितिः जायते। गोमन्यः इति स्थिते गोशब्दः इजन्तः अपि अस्ति, इच् प्रत्याहारस्य वर्णः अस्य अन्ते अस्ति ओ। अपि च एकाच् अपि अस्ति, अत्र एकः एव अच् अस्ति, सः कः? ओ। सम्यक्। अपि च अस्मात् परे मन्य इति खिदन्तमपि अस्ति। अतः अस्य
अम् इति आगमः भवति तर्हि स्थितिः जायते गो अम् मन्यः। अपि च एषः अम् यः आगमः कृतः अम् इति सः स्वादिषु पठित अम्वत् अस्ति, प्रत्ययवत् अस्ति। प्रत्ययस्य फलं किं जातं यत् औतोंशसोः इति गां गाः इति रूपाणां साधनाय औतोंशसो इति सूत्रस्य वयं प्रयोगं कुर्मः। तेन सूत्रेण अत्र ओकारस्य आ इति आदेशः क्रियते गोशब्दस्य ओ। तदर्थम् अम् प्रत्ययः परतः अपेक्षितः, शस् प्रत्ययः वा परतः अपेक्षितः। तद् गोशब्दनिरूपणावसरे शब्दाधिकारे पठ्यते। अतः प्रकृते गो इत्यस्य ओकारस्य आकारादेशः भवतु, तदर्थं प्रत्ययत्वातिदेशः कृतः अथवा प्रत्ययातिदेशः कृतः। औतोंशसो इति सूत्रस्य प्रवृत्तिः भवतु एतदर्थः। अतः ओकारस्य आजातः गा मु मन्य विभक्तिकार्ये कृते गां मन्यः इति रूपं सिद्धं भवति इत्यस्ति विषयः विशेषः। अस्तु महोदय, अवगतम् अवगतम्। अवगतं खलु मन्यः? ओतोंशसोः इति अं प्रत्ययो भवति इति कारणात् किल। आम् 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 तथा। परन्तु स्वादिकार अं प्रत्यय उक्तं तर्हि, परन्तु स्वादि अम् इति न उक्तं किल। ओतोंशसो ओत् अम ओकारान्त अंशस् प्रत्यये परे पूर्वपरयोः एकः आकारादेशः भवति इति उक्तं, परन्तु अं प्रत्ययः तु कुत्रापि भवितुम् अर्हति किल। स्वादिकार्यमेव भवेत् इति उक्तं वा। आ, हा औतोंशसोः इत्यत्र अंशसोः इत्यत्र अम् इत्यनेन प्रत्ययः एव गृह्यते। हा, ओ एतत् आगमः भवति नो हा चेत्। ओके ओके, यदि अस्तु एषः अस्तु। आगमः कृतः अत्र अस्तु अस्तु, अवगतम् तर्हि अवगतम्। तु ओके, प्रत्ययपरकत्वाभावे पूर्वपरयोः आ इति न स्यात् औतोंशसोः इत्यनेन। एवम्, अस्तु अस्तु अस्तु। आम् अधुना अवगतम्। अवगतं ओके, खलु? हा हा हा। इचः एकाचो अं प्रत्ययः अस्तु अस्तु, अवगतं महोदय। अस्तु, किमर्थं तत्र स्वादिवत् इति उक्तम् इति अवगतम्। आम् अन्यः इति अस्ति विषयः। इदानीम् एतत् सूत्रसम्बद्धाः अन्येपि विशेषाः पूर्वं पठिताः स्मार्यन्ते। तत्र शब्दाधिकारे एकं सूत्रं पठ्यते वांशसोः इति। अनेन सूत्रेण किं क्रियते? स्त्रीशब्दः यः अस्ति ईकारान्तः तस्य स्थाने विकल्पेन इयङ् इति आदेशः क्रियते यदा अम् अपि च शस् प्रत्ययः परतः भवति तदा। अतः तस्य सूत्रस्य स्मरणमपि भवति, प्रकृते उदाहरणानि अपि सिद्धानि भवन्ति। आत्मानं स्त्रियं मन्यते यः पुरुषः सः पुरुषः स्त्रियं मन्यः भवति अथवा स्त्रीं मन्यः भवति। अभिनयादिषु कुर्वन्ति खलु केचन, अथवा केचन स्वभावतः अपि तथा भवन्ति पुरुषाः। तेषां वार्तालापः हसनं चलनं महिलावत् दृश्यते। कदाचित् तेषु स्त्रीत्वगुणस्य आधिक्यमपि दृश्यते। तर्हि तादृशः पुरुषः यः आत्मानं स्त्रियं मन्यते सः स्त्रियं मन्यः अपि भवति, स्त्रीं मन्यः इत्यपि भवति। तर्हि किमपि नास्ति, सर्वाणि कार्याणि पूर्वदेव सन्ति। अमि शसि च वांशसोः इत्यनेन सूत्रेण विकल्पेन स्त्री इत्यत्र विद्यमानस्य ईकारस्य इयङ् इति आदेशः भवति। इयङः इय अवशिष्यते, अतः स्त्री मन्य। स्त्री इत्यत्र ईकारस्य इयङ् आदेशः स्त्रियं मन्य, स्त्रियं मन्य विभक्तिकार्ये कृते स्त्रियं मन्यः इति रूपं सिद्धं भवति। तत्र दीर्घः कथं जातः महोदय। दीर्घः कथं जातः स्त्रियं मन्य इत्यस्मिन्। अ, प्रथमे उदाहरणे वा? द्वितीय उदाहरणे स्त्री इति अस्ति किल। तत्र अ, ओ अ, स्त्री भिन्नः शब्दः अस्ति वा नो चेत्
तदेव शब्दः अस्ति किल, स्त्रीशब्दः एव अस्ति किल। आम्, स्त्री इति दीर्घान्त एव शब्दः। अस्तु तर्हि ह्रस्व ओके। आ, वांशसोः इत्यस्मिन् विकल्पेन इयङ् आदेशः भवति इति उक्तं किल। अस्तु अस्तु। आमाम्। एकस्मिन् पक्षे आ, अस्तु इयङ् रूपभे आदेशः जातः, मुमागमः इयङ् अपि अस्ति। आदेशः अस्तु। मुम् स्त्रियः अस्तु अस्त स्त्रीं स्त्रियः इयङ् आदेशः जातः, किञ्च अम् आगमः अपि अस्ति। अस्तु अस्तु स्तृ इय अम् मन्यः, स्त्रियं मन्यः। यत्र अपरस्मिन् पक्षे हा यत्र यत्र इयङ् इयङ् भवति स्त्रियं ह्रस्व इकारः भवति। हम्म, यत्र इयङ् आदेशः न भवति न तत्तु स्त्री इति स्त्रीयं भवति किल, किं भवति। स्त्री इति दीर्घः इकारः तथैव तिष्ठति। तदेव तर्हि तिष्ठति स्त्री किल। अमागमः भवति, स्त्री अम् स्त्रीं मन्यः, भवति। स्त्रीं मन्यः इति ओ भवति। एवं वा, अस्तु अस्तु अवगतम् अवगतम्। अमागमे सति च एतद् खित्यनव्ययस्य इत्यादिकं न भवति, नाम ह्रस्वः न भवति। स्त्रीं मन्यः नाम आम्। इयं यस्मिन् पक्षे न भवति तत्र अमागमः जातः खलु, केन, इचैकाचों प्रत्यवच्छ इत्यनेन। अमागमः तत्र इयः पक्षे अपि अस्ति, परन्तु इयं यस्मिन् पक्षे नास्ति तस्मिन् पक्षे अमागमे सति ह्रस्वः न प्रवर्तते। यथा कालिं मन्य एवं स्त्रीं मन्य इति न भवति, यतोहि अत्र अम् इति आगमः भवति। अतः स्त्रीं मन्य मन्यः इति न भवति, रूपद्वयमेव भवति। स्त्रियं मन्यः, स्त्रीं मन्यः इत्येवं रूपद्वयमेव अत्र अवगन्तव्यम्। एवं आम् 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 महोदय अवगतम् अवगतम्। तथा अस्ति। अग्रे पठामः। अग्रे अस्तु तर्हि तत्र दीर्घं सूत्रमस्ति किल। न न, अग्रे विचाराः एव सन्ति केचन, अस्तु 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 महोदय वदतु। उदाहरणानि सन्ति। नृ ओहो। नाम नृ शब्दं स्वीकृत्य कथं रूपं निर्मामः। यत् इच् एकाचं प्रत्यये एतत् सम्बद्धानि एव उदाहरणानि एतानि सन्ति। गां मन्यः इत्यत्र गोशब्दः इजन्तः एकाच्च दृष्टः, स्त्री इत्यत्र स्त्री इति इजन्तः एकाच्च दृष्टः। इदानीं नृ शब्दः अस्ति, सः एकाच् इजन्तः च अस्ति, अतः नरं मन्यः। तर्हि अत्रापि नृ अं मन्यः, अम् इत्यस्य सुबुलुक् भवति, अम् आगमः भवति। अम् आगमः यदा जायते तदा नृ अं मन्यः। सम्यक्। एवं स्थिते ऋतोङि सर्वनामस्थानयोः इति सूत्रम् अस्ति। यथा अमागमः कृतः खलु, सः इदानीं प्रत्ययवत् अस्ति। प्रत्ययः यदा सः कृतः तदा सार्वधातुकारधातुकयोः न क्षन्तव्यम्, ऋतोङि सर्वनामस्थानयोः अम् इति सर्वनामस्थानसंज्ञकः प्रत्ययः अम् परतः भवति, अतः अत्र गुणः भवति। न अर नर, न न अर नर अम् नरं मन्य, नरं मन्यः इति उदाहरणं सिद्धं भवति। ज्ञायते मन्यः। आम् आम् महोदय। एवं भुवम् आत्मानं भुवं मन्यते, भुवं मन्यः। अत्र कथं भू मन्यः, अमागमः, उवङादेशः अचिष्णुधातुर्वाङ् योर्यङु, ततः भुव अं मन्यः, भुवं मन्यः, एतच्च एवं सिद्ध्यति। स्पष्टम्। भुवं मन्यः अपि स्पष्टम्। आम्, भू भू इत्यस्य उवङ्गादेशः भवति किल आम् तत्र। आम्। भू अम् मन्य इति भवति। अस्तु अस्तु महोदय पश्यामि विग्रहादिकं सर्वं पूर्वदेव अस्ति, परन्तु अमागमानन्तरम् उवङादेशः, आ तावानेव हा हा व्यत्यासः भेदः उवङ्गादेशः अस्तु। अस्ति। अग्रे श्रियम् आत्मानं मन्यते श्रीमन्यं कुलम्।
श्रियम् आत्मानं मन्यते श्रीमन्यं कुलम्। तर्हि अत्र शी उपपदे, क्षन्तव्यं, शी इति कर्मण्य उपपदे मन् धातोः तदेव खश् श्यन् इत्यादिकं सर्वं कृत्वा श्रीमन्य इति स्थिते वस्तुतः ह्रस्वः न प्राप्नोति। श्रीमन्यः एवमस्ति खलु। श्रीशब्दस्य ह्रस्वः न प्राप्नोति। कथं न प्राप्नोति? खित्यनव्ययस्य इति सूत्रं किं वदति एकवारं पश्यामः। अजन्तस्येव ह्रस्वः क्रियते वा इति। खित्यनव्ययस्य खिदन्ते उत्तरपदे अनव्ययस्य ह्रस्वः स्यात् न कालीं मन्यः हरे ममागमः ह्रस्वो न बाधते। अस्तु, ह्रस्वः न बाध्यते अन्यथा पूर्वदस्य ह्रस्वः स्यात् ततः मुम्। अस्तु, तर्हि अत्र उदाहरणं यदस्ति खलु, आत्मानं श्रियम् आत्मानं मन्यते तर्हि श्री अस्तु अस्तु अस्तु, अत्र इयङादेशः भवति वा इति। सत्यं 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 तद् द्रष्टव्यं। पश्यन्तु, आत्मानं श्रीं मन्यते इति विग्रहः अस्ति खलु, श्री अं मन इति स्थिते आत्ममाने खश्च इत्यनेन किं कुर्मः? खश् प्रत्ययं कुर्मः, शन् कुर्मः, शनं कुर्मः, पूर्वदेव जायते, श्रीमन्य इति स्थितिः जायते। अत्र किं कथयति एषः? भाष्यकारवचनात् श्रीशब्दस्य ह्रस्वः मुमोः मुममोः नाम मुम् अपि च अम् इत्यनयोः अभावश्च इत्युच्यते। नाम भाष्यकारवचनसामर्थ्यानुसारमेव प्रकृते शीशब्दस्य यः अस्ति ईकारः तस्य ह्रस्वादेशः भवति, अपि च भाष्यकारस्य प्रमाणानुसारमेव अमागमः अथवा मुमागमः न भवति। इचैकाचं प्रत्यवच्यतेन अमागमः न भवति, अपि च अरुर्द्विषदजन्तस्य मम इत्यनेन मुमागमः अपि न भवति। अरुर्द्विषदजन्तस्य मम। हम्म। परन्तु शीशब्दस्य ह्रस्वः तर्हि प्रकृते किं खित्यनव्ययस्य इत्यनेन भवितुं नार्हति वा? कालिं मन्या इति साधितं खलु। तर्हि श्री कालिं मन्या यदि तर्हि अव्ययं नास्ति तत्रैव हम्म, भवति इति चिन्तयामि। सत्यं श्री इति अव्ययं नास्ति खलु। अनव्ययम् इति उक्तं किल। इजन्त एकाच भवति। हम्म। अस्मिन् विषये अग्रिमकक्षायां पश्यामः वा कृपया। अस्तु, तर्हि इतः एकवारं पुनः विचारयिष्यामः। हा, श्री एकवारं तत्र श्री एतावत् ईषत् मनसि तिष्ठति, नो चेत् गच्छति। श्री इत्यत्र श्रियम् आत्मानं मन्यते इत्यत्र अग्रिमकक्षायां द्रक्ष्यामः। अस्तु, तर्हि अद्यतनपाठम् अत्र उपसंहरामि। मङ्गलं कुरु। मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिर्हृदिवम् तोष्टुयमानोऽप्यगुणोऽपि विजयते तराम्। पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः अफ पाणिनिकात्यायनपतञ्जलिभ्यश्च विद्यासम्प्रदायकर्तृभ्यो ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च तत्र वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य ऊनसप्ततितमः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः। धन्यवादः महोदय। अस्तु, शुभरात्रिः।